अथ नवग्रह कवचम्। ॐ शिरो मे पातु मार्तण्डः, कपालं रोहिणीपतिः, मुखमङ्गारकः पातु, कण्ठं च शिशिनन्दनः, बुद्धिं जीवः सदा पातु, हृदयं भृगुनन्दनः, जठरं च शनिः पातु, जिह्वां मेदितिनन्दनः, पादौ केतुः सदा पातु, वाराः सर्वाङ्गमेव च, तिथयो अष्टौ दिशः पान्तु, नक्षत्राणि वपुः सदा, अंशौ राशिः सदा पातु, योगश्च स्थैर्यमेव च, शुचिरायुः शुचिपुत्री, युद्धे च विजयी भवेत्, रोगात् प्रमुच्यते रोगी, बन्धो मुच्येत बन्धनात्, श्रियं च लभते नित्यं, ऋषिष्टस्य न जायते, यः करे धारये नित्यं, तस्य रिष्टिर्न जायते, पठनात् कवचाश्चस्य, सर्वपापात् प्रमुच्यते, मृतवत्सा च या नारी, काकबन्ध्या च या भवेत्, जीववत्सा पुत्रवती भवत्येव न संशयः, एतां रक्षां कटेद्यस्तु, अङ्गः स्पृष्टामिवा पठेत्।